पितुः निमित्तम् गान्धारदेशस्य राजा धन्वीश्वरः परिजनैः सह मृगयार्थम् अरण्यं गतवान्। आदिनं परिश्रमः कृतः चेदपि तेन एकोऽपि पशुः न प्राप्तः मरणार्थम्। एवम् अटन् सः परिजनैः वियुक्तः अभवत्। बहुधा अटित्वा श्रान्तः सः एकस्य वृक्षस्य अधः उपविष्टवान्। तस्मात् वृक्षतः मादकः गन्धः निर्गच्छति स्म। अत्रान्तरे तेन एका अलौकिकसुन्दरी दृष्टा। निर्जने अरण्ये एषा अप्सरसदृशी कथं दृष्टिगोचरतां गता इति सः आश्चर्यम् अनुभूतवान्। तस्याः अनुपमसौन्दर्यात् आकृष्टः राजा तस्याः समीपं गत्वा उक्तवान्, हे सुन्दरि, का भवति? निर्जने अरण्ये भवती कथम् उपस्थिता? अहम् एतस्य देशस्य राजा अस्मि। भवतीं परिणेतुम् इच्छामि च। अहम् भवत्यै सर्वस्य अर्पयिष्यामि। स्वर्गसुखं भवत्यै कल्पयिष्यामि च। अतः भवती महाराज्ञी सती मम प्रासादे वसतु। मां सन्तोषसागरे मज्जयतु च इति। तस्यै गन्धर्वकन्यायै एषा प्रणयभिक्षा न अरोचत। मधुरवचनैः सह स्वस्य निराकृतिं प्रदर्शितवती। किन्तु राजा मोहवशात् पुनः पुनः तां परिणयम् अभियाचितवान्। एतस्मात् क्रुद्धा सा शापं दत्तवती, यस्याः दृष्टेः कारणतः भवान् एतत् सर्वं कुर्वन् अस्ति, सा भवतः दृष्टिः एव विलुप्ता भवतु इति। ततः सा आकाशमार्गं गत्वा अदृश्या अभवत्। तस्याः निर्गमनसमनन्तरम् एव राज्ञः दृष्टिशक्तिः विलुप्ता। सः बालः इव रुदन् महान्तं पश्चात्तापम् अनुभूतवान्। अत्रान्तरे तम् अन्विष्यन्तः परिजनाः तत्र आगताः। राज्ञः दुरवस्थां दृष्ट्वा ते नितरां खिन्नाः। राजा प्रवृत्तं सर्वं निवेदितवान्। ततः सः प्रासादं प्रति नीतः। राजवैद्यः आनायितः। सर्वं परीक्ष्य वैद्यः उक्तवान्, शापात् गता दृष्टिशक्तिः चिकित्सातः प्रतिप्राप्तुं नाशक्या। शापं दत्तवती एव शापात् मुक्तिम् अपि दातुम् अर्हति इति। राज्ञः धन्वीश्वरस्य पुत्रः निरञ्जनः साहसी धीरः पितृभक्तः च। सः पितुः कष्टं न असहत। सः निश्चितवान्, अहं गन्धर्वलोकं गत्वा तस्याः गन्धर्वकन्यायाः अनुग्रहं प्राप्य पितुः शापविमुक्तिं साधयिष्यामि एव इति। सः श्रुतवान् आसीत् यत् पूर्वदिशि अस्ति गन्धर्वलोकः इति। अतः सः पूर्वदिशिम् अनुसृतवान्। बहूनि दिनानि प्रयाणं कृत्वा सः एकम् अरण्यं प्राप्तवान्। दीर्घप्रयाणतः आहाराद्याभावतः च सः तत्र अचेतनः सन् अपतत्। यदा सः सचेतनः जातः तदा तस्य सेवां कुर्वतीं विकृतरूपां काचित् दृष्टवती। सा राजकुमाराय फलानि जलं च दत्तवती। यदा राजकुमारः सुस्थः जातः तदा सा उक्तवती, अहं काचित् पिशाची। भवान् मम निवासस्थानसमीपे अचेतनः सन् पतितः आसीत्। अहं भवन्तम् आनीय सेवां कृतवती। एतद् घोरारण्यं भवान् कथम् आगतः इति। राजकुमारः स्वपरिचयम् उक्त्वा तस्यै कृतज्ञतां समर्प्य उक्तवान्, मम प्राणान् रक्षितवती भवती देवता एव। गन्धर्वलोकं प्रति गमनार्थं मार्गं सूचयित्वा भवती अपरम् उपकारम् अपि करोतु कृपया इति। भोः साहसिक, गन्धर्वलोकः प्राप्तव्यः चेत् आकाशमार्गे सञ्चारः करणीयः। मानवाः तत् कर्तुं न अर्हन्ति। असाध्ये कार्ये किमर्थं प्रवृत्तिः भवतः इति पृष्टवती पिशाची। साध्यासाध्यताविषये न कापि चिन्ता मम।
कार्यसिद्धिं विना कदापि न प्रतिगमिष्यामि इति उक्त्वा ततः निर्गन्तुम् उद्युक्तः निरञ्जनः। तदा तस्य गमनं निवारयन्ती पिशाची उक्तवती, भोः, अलं गमनेन मम अपेक्षायाः पूरणं यदि भवता प्रतिज्ञायते तर्हि भवन्तं गन्धर्वलोकं प्रापयिष्यामि। तस्य अन्तः प्रवेशः कथम् इति तु भवता एव चिन्तनीयम् इति। यदि भवती मां गन्धर्वलोकं प्रापयेत् तर्हि भवत्याः अपेक्षा निश्चयेन पूरयिष्यामि इति राजकुमारः प्रतिज्ञां कृतवान्। ततः पिशाच्याः आदेशस्य अनुसारं राजकुमारः नेत्रे निमीलितवान्। अनन्तरक्षणे तौ गन्धर्वलोकस्य द्वारसमीपे आस्ताम्। इतः पूर्वम् अन्तःप्रवेशादिकं भवता चिन्तनीयम्। अहम् अत्रैव उपविश्य भवतः प्रतीक्षां करिष्यामि इति उक्तवती पिशाची मेघखण्डस्य कस्यचित् उपरि उपविष्टवती। गन्धर्वलोकं प्रविष्टवन्तं नरतरुणं दृष्ट्वा आश्चर्यचकिताः गन्धर्वकन्यकाः तं गन्धर्वराजसमीपं नीतवत्यः। निरञ्जनः गन्धर्वराजं नमस्कृत्य स्वस्य आगमनस्य उद्देश्यं पितुः दुर्दशां च विस्तरेण वर्णितवान्। एतत् श्रुत्वा गन्धर्वराजः नितरां सन्तुष्टः। सः स्वपुत्रीं पुष्पलताम् आदिष्टवान्। एतस्य पित्रे का शापं दत्तवती इति ज्ञात्वा वदतु। तदा पुष्पलता उक्तवती, एतस्य पित्रे शापं दत्तवती अहम् एव, यतः सः मम अपमाननं कृतवान् आसीत्। पुष्पराजस्य वृक्षस्य समीपे विहरन्तीं माम् उद्दिश्य मां परिणयतु इति सानुरोधं वदन् सः मम कार्ये विघ्नम् उत्पादितवान्। आस्थाने अनुरागः प्रदर्शितः तेन इति। राजकुमारः पितुः प्रतिनिधित्वेन क्षमां प्रार्थयन्, देवी, भवत्याः अपूर्वं सौन्दर्यं तस्य विवेकम् अनाशयत्। अज्ञानवशात् तेन प्रमादः कृतः। इदानीं सः पश्चात्तापदग्धः अस्ति। तस्य व्यवहारः भवतीम् आखेदयत् यत् तदर्थम् अहं क्षमां याचे। तं शापमुक्तं करोतु इति विनयेन प्रार्थये इति उक्तवान्। राजकुमारस्य विनम्रतां शिष्टतां च दृष्ट्वा पुष्पलता नितरां सन्तुष्टा। गन्धर्वलोकप्राप्त्यर्थं तेन यत् साहसं कृतं तत् श्रुत्वा सा आश्चर्यचकितापि। अन्ते सा एकं पुष्पं यच्छन्ती उक्तवती, इतः गतः भवान् एतेन पितुः नेत्रे यदि स्पृशति तर्हि भवत्पिता दृष्टियुक्तः भविष्यति। किन्तु एतदर्थं नियमः अस्ति यत् इतः पूर्वं भवता वचनभङ्गः न कृतः स्यात्, अग्रे न करणीयः अपि। यदि वचनभङ्गः क्रियते तर्हि भवतः पितुः दृष्टिः पुनरपि विलुप्ता भविष्यति इति। पुष्पं स्वीकृत्य पुष्पलतायै कृतज्ञतां समर्प्य तस्याः गन्धर्वराजस्य च अनुज्ञां प्राप्य निरञ्जनः गन्धर्वलोकात् बहिः आगतवान्। पिशाची द्वारसमीपे एव आसीत्। सा तं गान्धारराजधानीं प्रापय्य, असम्भवम् अपि भवदीयं कार्यं सम्भवयोग्यं कृतवती अहम्। मम अपेक्षा पूरयिष्यते इति भवता प्रतिज्ञा कृता खलु। भवान् मां परिणयेत् इति मम अपेक्षा इति उक्तवती। अनुमतं मया। भवत्या यत् उपकृतं तदर्थं यत्किमपि कर्तुं सिद्धः एव अस्मि अहम्। भवती क्षणं प्रतीक्षां करोतु। पितुः दृष्टिशक्तिम् उज्जीव्य एषोऽहम् आगच्छामि इति उक्त्वा राजकुमारः प्रासादं प्रविष्टवान्। पुष्पलतया दत्तेन पुष्पेण धन्वीश्वरस्य नेत्रे यदा स्पृष्टे तदा सः दृष्टिमान् जातः। राजा नितरां सन्तुष्टः। समग्रे राजभवने आनन्दतरङ्गाः उत्पन्नाः। अनन्तरे निरञ्जनः गन्धर्वलोकयात्रां पितरं विस्तरेण निवेद्य पिशाची समीपम् आगत्य उक्तवान्, अहं भवतीं परिणेतुं सिद्धः।
किन्तु विवाहानन्तरं भवत्या प्रकोष्ठात् बहिः न आगन्तव्यम्, यतः भवतीं दृष्ट्वा सर्वे भीताः भवेयुः इति। पिशाची सन्तोषेण एतं नियमम् अङ्गीकुर्वती उक्तवती, भवान् यथा आदिशत् तथा करिष्यामि इति। अनन्तरं तौ गान्धर्वविधिना विवाहितौ जातौ। विवाहसमनन्तरम् एव पिशाची राजकुमारित्वेन परिवृत्ता जाता। निरञ्जनः ताम् आश्चर्यातिरेकेण पश्यन् स्थितवान्। तदा सा हसन्ती उक्तवती, राजकुमार, किम् आश्चर्येण? अहम् इदानीं वस्तुतः राजकुमारी अस्मि। मम पिशाचजन्म अपगतम्। अहम् वत्सदेशस्य राजकुमारी। पिशाचजन्मतः भवान् माम् उन्मुक्तां कृतवान् यत् तदर्थम् अहम् कृतज्ञा अस्मि। एकदा कश्चन मुनिः मयि अनुरागं प्राप्य मम पितरं प्रार्थितवान् यत् एताम् अहं परिणयेष्यामि इति। शापभीत्या मम पिता एतं प्रस्तावम् अङ्गीकृतवान्, किन्तु मया निराकृतिः प्रदर्शिता। एतस्मात् कुपितः सः मुनिः शापं दत्तवान् यत् भवती पिशाचजन्म प्राप्नोतु इति। मम पित्रा दैन्येन सः बहुधा प्रार्थितः। तदा मुनिः उक्तवान्, कश्चन राजकुमारः पिशाचीरूपिणीम् एताम् परिणेष्यति चेत् एषा शापात् मुक्ता भविष्यति इति। सौभाग्यवशात् अद्य स च शुभसमयः मया प्राप्तः इति उक्तवती राजकुमारी। राजकुमारः पितरं प्रवृत्तं सर्वं विस्तरेण निवेदितवान्। ततः राजकुमारी राजकुमारयोः विवाहः सवैभवं सम्पन्नः। कथा समाप्ता।